धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम् वरः धन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः
श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम् वरः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम् वरः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरजो निजः त्रिसामासामगः सामनिर्वाणम् भेषजम्भिषक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः परागणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशजः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम् वरः